श्री गणेशाय नमः। श्री सत्यनारायण व्रत कथा। मूल संस्कृत पाठ। अब श्री सत्यनारायण व्रत कथा प्रथम अध्याय। श्री सत्यनारायण व्रत की महिमा तथा व्रत की विधि। व्यासवाचः। एकदा नैमिन्यसारण्ये ऋषय श्रवणकादय पप्र सुमुनयः सर्वे सुतं पौराणिकं खलु। ऋषिर्वाचः। व्रतेन तपसा किं वा प्राप्ते वाञ्छितं फलं तत्सर्वं श्रोतुमिच्छामः कथयस्व महामुने। सुतवाच। नारदेव समापृष्टो भगवान् कमलापति सुरेश्वर्जय यथैवाहं तृणध्वं समाहिता। एकदा नारदो योगी प्रानुग्रह कांक्षया पर्यटन विविधान् लोकान् मृत्युलोकान् मुपागतः। ततो दृष्ट्वा जनान् सर्वान् नानाक्लेशः समन्वितान् नानाजोनिसम्पन्नान् क्लेशयमानः स्वकर्मभिः केनोपायेन चेतेषां दुःखनाशो भवेत् ध्रुवम् इति सञ्चितमनसा विश्वलोकं गतस्तदा। तत्र नारायणं देवं शुक्लवर्णं चतुर्भुजं शङ्खचक्रं गदा पद्मं वनमाला विभूषितं दृष्टां तं देवदेवेशम् स्तोतुं समुपचक्रमे। नारदवाच। नमो वाङ्मनसातीतः रूपानन्तशक्तये आदिमध्यान्तहीनाय निर्गुणाय गुणात्मने सर्वमासादिभूताय भक्तानामार्तिनाशिने। श्रुतां स्तोत्रतो विष्णु नारदः प्रत्यभाषतः। श्री भगवान वाच। किमर्थं मागतोऽसि त्वं किं ते मनसि वर्तते कथस्व महाभाग तत्सर्वं कथयामि ते। नारदवाच। मृतलोके जना सर्वे नानाक्लेशः समन्विता नानाजोनिसमुत्पन्ना पञ्चते पापकर्मभिः तत्कथं समेनाथं लघुपायेन तद्ददः श्रोतुमिच्छामि तत्सर्व कृपास्ते यदि ते मयि। श्री भगवान वाच। साधु पृष्ठ त्वया वत्सः लोकानुग्रह कांक्षया यत्कृता मोच्यते मोहात् तत्क्षुण्वं वदामि ते। वर्तमस्ति महत्पुण्यं स्वर्गे मृत्ति च दुर्लभं तव स्नेहान्मया वत्सः प्रकाशं क्रियते धुना। सत्यनारायणस्यैव व्रतं सम्यक् विधानतः कृत्वां सद्य सुखं भुक्त्वा परत्रं मोक्षमाप्नुयात्। तच्छ्रुत्वा भगवद्वाक्यं नारदो मुनिब्रवीत्। नारदवाच। किं फलं किं विधानं च कृतं केनैव तद्व्रतं तत्सर्वं विस्तारात् ब्रूहि कदा कार्यं कृतं प्रभो। श्री भगवान् वाच। दुःखशोकादिदं शमनं धनधान्या प्रवर्धनं सौभाग्य संततिकरं सर्वत्र विजयप्रदं यस्मिन् कस्मिन् दिने मृत्यु भक्ति श्रद्धा समन्वितः। सत्यनारायणं जीवं जज्ञश्चैव निशामुखे ब्राह्मणे बान्धवश्चैव सहितो धर्म तत्परः। नैवेद्यं भक्तो दद्यात् सम्पादं भक्ष संयुतं रम्भाफलं घृतं क्षीरं गोधूम्यश्च चूर्णकम् अभाविशाली चूर्णं वा शर्करा वा गुडः तथा सम्पाद सर्वभक्षामि चैकीकृत निवेदयेत्। विप्राय दक्षिणां दद्यात् कथां श्रुत्वां जनैः सह ततश्च बन्धुभिः सार्धं विप्रास्य प्रतिभोजयेत्। प्रसादं भक्षेत् भक्त्या नित्यगीतादिकं चरेत् ततश्च स्वगृहे गृहं गच्छेत् सत्यनारायणस्मरणम्। एवं कृते मनुष्याणां वाञ्छितसिद्धिः भवेत् ध्रुवं विशेषतः कलियुगे लघुपायोऽस्ति भूतले। इति श्रीस्कन्दपुराणे रीवाखण्डे सत्यनारायण व्रतकथायां प्रथमोऽध्याय। बोले वृंदावन बिहारी लाल की जय। श्री कृष्ण भगवान की जय। सत्यनारायण भगवान की जय। सत्यदेव भगवान की जय। अथ श्री द्वितीयोऽध्याय। सुतवाच। अथान्यतः संप्रेक्ष्यामि कृतं येन पुरा द्विजा कश्चित् काशीपुरे रम्ये हासीद् विप्रोति निर्धन
श्रोत्रिङ्गभ्यां व्याकुलो भूत्वा नित्यं ब्रह्मभूतले दुःखितं ब्राह्मणः दृष्ट्वा भगवान् ब्राह्मणः प्रियः ब्राह्मणरूपस्थं प्रपक्षं द्विजमादरात् किमर्थं भ्रमसे विप्रं महिनित्यं सुदुःखितः तत्सर्वं श्रोतुमिच्छामि कथ्यतां द्विजसत्तमः ब्राह्मणवाच ब्राह्मणोति दरिद्रोऽहं भिक्षार्थवे भ्रमे महीन् उपायं यदि जानासि कृपया कथय प्रभो वृद्धब्राह्मणवाच सत्यनारायणो विष्णु वाञ्छितार्थ फलप्रद तस्य त्वं पूजनं विप्रं कुरुस्वं व्रतमुत्तमं यत्कृत्वा सर्वदुःखेभ्यो भोक्तो मुक्तो भवति मानवः विधानं च व्रतस्यापि विप्रास्य भाष्ययत्नतः सत्यनारायणो वृद्धन्त्रवान्त्रधीयतः तदा व्रतं करिष्यामि यदुक्तं ब्राह्मणवे इति संचित्तिप्रसो रात्रौ निद्रा न लब्धवान् ततः प्रातः समुत्थाय सत्यनारायण व्रतं करिष्यम् इति संकल्प भिक्षार्थमगद्विजः तस्मिन्नेव दिने विप्रं प्रचुरं द्रव्यमाप्तवान् तेनैव बन्धुभिः सार्ध सत्यस्य व्रतमाचरत् प्रदुःखविनिर्मुक्तः सर्वसम्पत्समन्वितः बभूव स द्विजश्रेष्ठो तस्य व्रतस्यास्य प्रभावतः ततः प्रभृति कालं च मासी मासी व्रतं कृतम् एवं नारायणस्वेदं व्रतं कृत्वा द्योत्तमः सर्वपापविनिर्मुक्तो दुर्लभं मोक्षमाप्तवान् व्रतमस्य यदा विप्रं पृथिव्यां संकरिष्यति तदैव सर्वदुःखं तु मनुजस्य विनश्यति एवं नारायणोक्तं नारदाय महात्मने मया तत्कथनं विप्रां किमन्तः कथयामि वः ऋषिरुचुः तस्माद् विप्राच्युतं केनं पृथिव्यां चरितं मुने तत्सर्वं श्रोतुमिच्छामः श्रद्धा अस्माकं प्रजायते श्रुत्वाच शृणुद्धं मुनयः सर्वे प्रत्यङ्गेन कृतं भुवि एकदा च द्विजवरो यथा बिभौ विस्तरे बन्धुभिः स्वजनैः सार्धं व्रतं कर्तुं समुद्यतः एतस्मिन् तरे काले काष्ठकीता समागतं बहिकाष्ठं च संस्थाप्य विप्रस्य गृहमाययो तृष्णा पीडितात्माश्च दृष्ट्वा विप्रं कृतं व्रतं प्राणिपत्यं द्विजं प्राहं किमदं कृते त्वया कृते किं फलमाप्नोति विस्तारवद् मे प्रभो विप्रवाच सत्यनारायणेदं व्रतं सर्वे सिप्तप्रदं तस्य प्रसादान् मे सर्वः धनधान्यादिकं महत् तस्मादेतं व्रतं ज्ञात्वा काष्ठे क्रीताति हर्षति पौजलो प्रसादं च भुक्त्वा स नगरं जो सत्यनारायणं देवं मनसा इति चिन्तयन् काष्ठविक्रतो ग्रामे प्राप्ते च धनं तेनैव सत्यदेवस्य करिष्ये व्रतमुत्तमम् इति सञ्चितमनसा काष्ठे स्थातु मस्तके जगामनगरे रम्ये धरणां तत् संस्थिति तद्दिने काष्ठमूल्यं च द्विगुणो प्राप्तवान् स ततः प्रसन्नहृदयं सुपक्वं कदलीफलं शर्कराघृतदुग्धं च गोधूम्यस्य चूर्णकं कृतैकत्र सम्पाद स गृहीत्वा स्वगृहं जयो ततो बन्धुं समाहूय चकार विधिना व्रतं तदा व्रतस्य प्रभावेन धनपुत्रान्वितो भवत् इह लोके सुखं भूत्वा चान्ते सत्यपुरं जयो इति श्रीस्कन्दपुराणे रीवाखण्डे श्री सत्यनारायण व्रतकथायां द्वितीयोऽध्याय। वृंदावन बिहारी लाल की जय, श्री कृष्णचंद्र भगवान की जय, उमापति महादेव की जय, सत्यनारायण भगवान की जय। अथ श्री तृतीयोध्याय राजा उल्कामुख साधु वणिक एवं लीलावती कलावती की कथा। तृतीयोध्याय सुतवाच पुनरग्रे प्रवक्ष्यामि शृणुद्धं मुनिसत्तमा पुरा चोल्कामुखो नाम निरपाश्चाति महामति जितेन्द्रिय सत्यवादी जयो देवालयं प्रति दिने दिने धनदत्त्वा द्विजान् सन्त्योत्सुधि भार्जातस्य प्रमुग्धा च सरोजा वदना सती भद्रशीला नदी तीरे सत्यस्य व्रतमाचरत् एतस्मिन् तरे तत्र साधुरेका समागता वाणिज्यार्थ बहुधनरैके परिपूरितः नाव संस्थाप्यत तीरे जगाम निपम्पति दृष्टा स वर्तिनं भूपं प्रपक्षं विन्यान्वितः साधुवाच किमिदं कुरुषे राजन् भक्तियुक्तेन चेत्सा प्रकाशं कृ तत्सर्वं श्रोतुमिच्छामि साम्प्रतं
राजोवाच पूजनं कृते साधु विष्णुरतुलते स व्रतं च स्वजनैः सार्धं पुत्रवाद्याप्तिकामयाः भूपस्य वचनं श्रुत्वा साधु प्रोवाच सादरं सर्वकथमे राजं करिष्येऽहं तवोदितं ममापि सन्ततिः नास्ति एतत् मा जायते ध्रुवं ततो निवृत्तवान् वाणिज्यात् सानन्दो गृहमागतः भारजायक तं सर्वं व्रतं सन्ततिदायकं तदा व्रतं करिष्यामि यदाति सन्तति भवेत् इति लीलावती प्राह पत्नी साधु ससत्तमः एकस्मिन् दिवसे तस्या भारजा लीलावती सती व्रतयुक्तानन्दचित्ता भवद्धर्मपरायणा गर्भिणी सा भवत् तस्या भारजा सत्यः प्रसादतः दशमी मासे वै तस्या कन्यारत्न जायत दिने दिने सा ववृद्धे शुक्लपक्षे यथा शशि नाम्ना कलावती चेति तन्नामकरणं कृतं ततो लीलावती प्राह स्वामिदं मधुरं वचः न करोषि किमर्थं वै पुरा संकल्पितव्रतं साधुवाच विवाह समेत तस्या करिष्यामि व्रतं प्रिये इति भारजा समावस्यास्य जगाम नगरं प्रति ततः कलावती कन्या ववर्धे पितृस्मणि दृष्टां कन्यां ततः साधु नगरे सखीभिः सह मन्त्रित्वां तं दूतं प्रेषयामास धर्मवित् विवाहार्थं च कन्यायां वरश्रेष्ठ विचार्य तेन च दूतोऽसौ काञ्चनं नगरं जजौ तस्मादेकं वणिक्पुत्रं समादाय गतो हि सः दृष्ट्वा तु सुन्दरं बालं वणिक्पुत्रं गुणान्वितः ज्ञातभिः बन्धुभिः सार्धं परितुष्टेन चेतसा दत्तवान् साधुपुत्राय कन्याविधि विधानतः यतो भाग्यवशात् तेन विस्मृतं व्रतमुत्तमं विवाह समेतस्यास्तेन दृष्टोऽभवत् तः प्रभु तः कालेन नियतो निजकर्म विशारदः वाणिज्यार्थतः शीघ्रं जामात्र सहितो वणिक् रत्नसारपुरे रम्ये गत्वा सिन्धु समीपतः वाणिज्यात् करोत्साधु जामाता श्रीमता सह तौ गतो नगरे रम्ये चन्द्रकेतु निपस्य च एतस्मिन्नेव काले तु सत्यनारायणः प्रभु प्रतिज्ञामालोक्यं शापं तस्मै प्रदत्तवान् दारुणं कृष्णं चास्य मधुख भविष्यति एकस्मिन् दोषे राज्ञो धनमादाय तस्करः तत्रैव चागतश्चोरो वाणिज्यो यत्र संस्थितो तपश्चाद्वाकान् दूतान् दृष्टान् भित्तेन चेत्सा धन संस्थाप्य तत्रैव स तु शीघ्रमलक्षितः ततो दूता समायाता यत्रास्ति सज्जनो वणिक् दृष्टां नृपधनं तत्र बद्धानीतो वणिक्सुतो हर्षेण धावमानाश्च प्रोसुनृपः समीपतः तस्करोदो समानीतो विलक्ष्याज्ञाप्यः प्रभो राज्ञा ज्ञप्ता सतः शीघ्रं दृढं बद्ध्वा दूता भुवौ स्थापितौ द्वौ महादुर्गे कारागारे विचारतः माया सत्यदेवस्य न श्रोतु कृत्योचः अतस्य योधनं राज्ञां गृहीतां चन्द्रकेतूनाम् तक्षापाश्चतयोगेः भारजा चैवाति दुःखिता चरणाप्रहतं सर्वगृहे अक्ष स्तंभनम् आदिव्याधि समायुक्ता च्युत पिपासाति दुःखिता अन्नचिन्ता प्राप्त्वा ब्रह्मं च गृहे गृहे कलावती तु कन्यापि ब्रह्मं पतिवासरम् एकस्मिन् दिवसे जाता क्षुधाता द्विजमन्दिरं गत्या पश्यद्वतं तत्र सत्यनारायणस्य च उपविशं कथां श्रुत्वां वरं प्रार्थित्वेऽपि प्रसादं भक्षणं कृत्वा जयोरात्रो गृहं प्रति माता कलावती कन्या कथयामास प्रेमतः पुत्री रात्रौ सा कुत्रं किं ते मनसि वर्तते कन्या कलावती प्राह मातरं प्रति सत्वरं द्विजालयं व्रतं मात्र दृष्टवांश्चित् सिद्धिदं तत्तुका कन्यका वाक्यं व्रतं कर्तुं समुदिता सा मुदातु वणिक्भार्जा सत्यनारायणस्य च व्रतं चक्रे शिवे साध्वी बन्धुभिः स्वजनैः सह भर्तुजा मातरो क्षिप्रं मागच्छेतां स्वमाश्रमम् अपराधं च मे भर्तुजा मातु क्षन्तुमर्हसि व्रतेनानेन तुष्टोऽसौ सत्यनारायणः पुनः दर्शयामास स्वप्नं हि चन्द्रकेतुर्निपोत्तमं बन्धनोमोच प्रातः वणिजो नृपसत्तमं दियं धनं च तत्सर्वं गृहीतं यत्त्वाधुना नो चित्वां त्वं नाशिष्यामि स राज्यधनपुत्रकं
एवाभास्य राजानां ध्याने गम्यो भवत् प्रभु। ततः प्रभात समये राजा च स्वजनैः सह उपविश्य सभा मध्ये प्राहं स्वप्नं जनं प्रति बद्धो महाजनो शीघ्रः मोचयतो वणिक्सुतः इति राज्ञो च श्रुत्वा मोचित्वा महाजनो समानीय निपासाग्रे प्राहुस्ते बिन्वाणितः अनिक्तो वणिक्तो मुक्तो निगणबन्धनात् ततो महाजनो नत्वा चंद्रकेतु निपोत्तमम् अस्मरन्तों पुरोविडतान्त नोचर्तु ब्रियविहिलवो। राजा वणिक् सुतो विच्छ वचः पुर्वाच सादरं दैवात् प्राप्त महदुःख मिदानि नास्ति भयम् तदा निगड् सत्यागम क्षौरकर्माद्यकार्यत् वस्त्रालंकार दत्वां परितोष्य निपस्सितो पुरस्कृत्य वणिक् पुत्रो वत्सातो यत् वृषं पुराणितं च द्रव्यं द्विगुणं कृत दत्तवान् पूर्वाचं च ततो राजा गच्छ साधु निजाश्रमं राजानां प्राणिपत्याहं गन्तव्यं तत्पश्चातः इत्युक्त्वा तो महावैश्यो जगमतु स्वगृहं प्रति। इति श्री स्कंदपुराणे रेवाखंडी सत्यनारायण व्रत कथायां तृतीयोध्याय। वृंदावन बिहारी लाल की जय, श्री कृष्णचंद्र भगवान की जय। अथ श्री चतुर्थ अध्याय। शुद्धवाच जात्रार्थ कृतवान् साधु मंगलायन पूर्विकां ब्राह्मणभ्यो धनत्वा दातु न ग्रम्यो कियद्दूरे गतो साधु सत्यनारायण प्रभु जिज्ञासां कृतवान् साधु किमस्ति तव न स्थितं तो महाजनो मत्तो हेलया च प्रहस्वे कृतं प्रेक्षिमु दण्डेन मुद्राणि तु किमक्षसि लतापत्रादिकं चैवं वर्तते तृणो मम निष्ठुरं च वचं श्रुत्वा सत्यं भवतु ते वचः एव मुक्ता गता शीघ्र दण्डी तस्य समीपतः कियद्दूरे गतोस्तकृत्वा स्तसिन्धु समीपतः गते दण्डिनी साधुश्च कृतनित्यं कृतस्तदा उत्थितां तृणीं दृष्टां विस्मयं परमं जयो दृष्टालतादिकं चैव मुष्चूर्णेत् पद्भुवि लब्धसंज्ञो वणिक्पुत्रः तचिन्तामिन्तो भवत् तदा तु दुहितु कान्तो वचनं चिद्ब्रवीत् किमर्थं कृति शोकः शापो दत्तस्य दण्डिनां शक्यतेन सर्व हि क्रतुचात्रण संशयः तत्क्षणं याम वाञ्छितार्थो भविष्यति। जामात्रो वचनं श्रुत्वा तत्कासङ्गतस्था दृष्ट्वा च दण्डिनः भक्त्या नतः प्रवाच सादरं चमस्वं चापराधं मे उक्तौ तौ सन्निधौ एवं पुनः पुनः नत्वा महाशोको कुलो भवेत्। पूर्वाचं वचनं दण्डी विलपत्यं विलोक्य च मौरोदे शृणु मदाक्यं पूजा बहिर्मुख ममाज्ञः च दुर्बुद्धिर्लब्धदुःखं मुहुर्मुहुं तक्षत्वा भगवद्वाक्यम् असुधिकृतो समुद्यतः। साधुवाच तन्माया मोहिता सर्वे ब्रह्मादि स्त्रीद्योक्षः न जानन्ति गुणान् रूपं त्वा आस्यमिदं प्रभो मोढोऽहं त्वं कथं जाने मोहितस्व माया प्रसिद्धं पूजिष्यामि यथा विभो विस्तरै पुरावितं च तत्सर्वं त्राहि मां शरणागतं श्रुत्वा भक्तियुक्तं वाक्यं परितुष्टो जनार्दनः वरं च वाञ्छितं दत्त्वा तत्रैवान्त्रते हरि ततो नाव समारुह्य दृष्ट्वा वित्परपूरितां कृपया सत्यदिवस सफलं वाञ्छितं मम इक्त्वा स्वजनैः सार्धं पूजां कृत्वं यथाविधि हर्षेण चाभवत् पूर्णः सतदिव प्रसादतः नाव संयोज्य यत्नेन स्वदेशगमनं कृतं। साधु जामातरः प्राह पश्य रत्नः पुरीमं दूतं च प्रेषयामास निजवित्तस्य रक्षकम्। ततोऽसौ नगरं गत्वा साधु भार्या विलोक्य च पूर्वाचं वाञ्छितं वाक्यं नता बन्धाञ्जलि सदा निकटे नगरस्य वः जामात्र सहितो वणिक् आगतो बन्धुवर्गश्च वित्तश्च बहुभियुतः श्रुत्वा दुत्मुखात् वाक्यं महाहर्षवती सती सत्यपूजां ततः कृत्वा पूर्वाचं तनुजां प्रति व्रजामि शीघ्रमागच्छ साधु सन्दर्शनाय च इति मातृवच श्रुत्वा व्रतं कृत्वा समाप्य च प्रसादं च परित्यज्य गतां सापि पतिं प्रति तेन रुष्टो सत्यदेवो भ्रताणां तरणि तथा संगृत्ते च धनै सार्धञ्जलि तस्यामुपज्यतः ततः कलावती कन्या न लोक्यं निजं प्रतिं शोकेन महता तत्र रुदन्ति चापद्भुवि दृष्टां तथा विधानावः कन्या च बहु दुःखितां भीतेन मनसा साधु किमास्यमिदं भवेत्
चिन्त्य मानसः सर्वे बहुविस्तरिवाहका ततो लीलावती कन्या दृष्टा वा विलापवेत् विलापाति दुःखेन भर्तारं छिद्रमब्रवीत् इदानीं नौकया साधं कथं सुहृदलक्षितः न जाने कस्य देवस्य हेलया च वशाहृताः सत्यदेवं महात्म्यं ज्ञात्वा केन शक्ते इत्युक्त्वा विलापैव ततश्च स्वजनैः सह ततो लीलावती कन्या क्रोधे कृत्वा रोधः ततः क्लावती कन्या नष्टे स्वामिनि दुःखिता घृत्वां पादुकां तस्यानुगन्ति च मनोदधे कन्याश्चरितं दृष्ट्वा सभार्ज्य सज्जनो वणिक् अतिशोकेन सन्तति चिन्त्यमास धर्मित् हर्तं वा सत्यदेवेन भ्रान्तोऽहं सत्यमायया सत्यपूजां करिष्यामि यथा विभव विस्तरे इति श्रवान् समाहूय कथित्वा मनोरथं नत्वा च दण्डवत् भूमौ सत्यदेवं पुनः पुनः ततस्तु सत्यदेवो देवानां दीनानां परिपालकः जगाद वचनं चनं कृपया भक्तवत्सलः त्यक्त्वा प्रसादं ते कन्या प्रति दृष्टु समागताः ततो दृष्ट्वा भवतस्याः कन्याकायाः प्रतिध्रुवं गृहं गत्वा प्रसादं च भुक्त्वा सा यात्येत् पुनः लब्धभर्तृ स्तोपादो भविष्यति न संशयः कन्यका तादृशं वाक्यं श्रुत्वा गगनमण्डलात् क्षिप्रं ददा गृहं गत्वा प्रसादं च भोजसः पश्चात् सः पुनरागत्य ददर्श स्वजनं प्रतिं तः क्लावती कन्या जगादं पितरं प्रति इदानीं च गृहं याहे विलम्बे कुरुषे कथं तच्छ्रुत्वा कन्यका वाक्यं सन्तुष्टो बुद्धमणिक्षुतः पूजनं सत्यदेवस्य कृत्वा विधि विधानतः धने बन्धुगणे सार्धं जगाम निजमन्दिरं पौर्णमास्यां च सङ्क्रान्तौ कृतवान् सत्यस्य पूजनं यहलोके सुखं भूत्वा शान्तिः सत्यपुरं इति श्रीस्कन्दपुराणे वाखण्डे सत्यनारायण व्रत कथायां चतुर्थोध्याय। वृंदावन बिहारी लाल की जय, श्री कृष्णचंद्र भगवान की जय, उमापति महादेव की जय। अथ श्री पंचमोध्याय। सुदवाच अथान्य प्रोक्षा में शृणुतं मुनिसत्मा आसीत् तुंगध्वजो राजा प्रजापालन तत्परः प्रसादं सत्यदेवस्य त्यक्त्वा दुःखमाप सः एकदा स वनं गत्वा हत्वा बहुविधान् पशून् आगत्य वटमूलं च दृष्ट्वा सत्यस्य पूजनं कूपाकृतवन्तु सन्तुष्टा भक्तियुक्ता स बान्धवाः राजा दृष्ट्वा तु दर्पेण न गतो नरनाम सह ततो गोपगणा सर्वे प्रसादं निर्सन्निधौ संस्थाप्य पुनरागत्य भुक्त्वा सर्वे स्तं ततः प्रसादं सन्तज्यं राजा दुःखमाप्सः तस्य पुत्रशतं नष्टं धनधान्यादिकं च यत् सत्यदेवेन तत्सर्वं नाशितं मम निश्चितम् अतस्त्रैव गच्छामि यत्र देवस्य पूजनं मनसा तु विनिचिन्त्य गोपालसन्निधौ ततोऽसौ सत्यदेवस्य पूजां गोपगणैः सह भक्तिश्रद्धान्वितो भूत्वा चकारं विधिनां नृपः सत्यदेव प्रसादेन धनपुत्रान्वितोऽभवत् इहलोके सुखं भूत्वा चान्ते सत्यपुरं यमिदं कृते सत्यं व्रतं प्रमदृढं शृणोति च कथां पुण्यां भक्तियुक्ताः फलप्रदां धन्यधान्यादिकं तस्य भवेत् तत्प्रातः दरिद्रो लभते वित्तं बुद्धो मुच्यते बन्धनात् भीतो भयात् मुक्ति सत्यमेव न संशय इषिप्तं च फलं भुक्त्वा चान्ते सत्यपुरं व्रजेत् इति वा कथं विप्रां सत्नानः व्रतं यत् कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः विशेषतः कलियुगे सत्यपूजां फलप्रदाः केचित् कालवधि सन्ति सत्यमिदं तमेव च सत्नानं केचित् सद्देवं तथा परे नानारूपधरो भूत्वा सर्वे सामित्सप्रदं भविष्यति कलौ सत्य व्रतरूपी सनातन श्रीविष्णुनां धृतं रूपं सुरेशा मे सप्रदं यमिदं पठति नित्यं शृणोति मुनिसत्तमः तस्य सन्ति पापानि सतदेव प्रसादतः व्रतं यस्तु कृतं पूर्वं सत्तानश्यतः तेषां त्वभर्जनमानि कथ्यामि मुनीश्वराः सदानन्दो महाप्राज्ञः सुदामनो ब्राह्मणो बहुत् तस्मिन् जन्मनि श्रीकृतं ध्यात्वा मोक्षमापः काशभारः बहुबिल्लः गुराजः बभूवः तस्मिन् जन्मनि श्रीरामं सेव्यं मोक्षमिगामवे उल्कामुखो महाराजो नृपदस्रोतो भवेत् श्रीरङ्गनाथ सम्पूज्यं श्रीवैकुण्ठं तथागतं धार्मिक सत्यसन्धस्य साधु मूर्धजो भवेत् देहार्थककृच्छित्वा मोक्षवापः तुंगध्वजो महाराज श्याम भवत् किल
सर्वान् भगवतान् कृत्वां श्रीवैकुण्ठं तथागतं भूत्वा गोपासति सर्वे ब्रजमण्डलवासिनः निहत्थं राक्षसान् सर्वान् गोलोकान् तु तदायु। इति श्री स्कंदपुराणे रेवाखंडे श्री सत्यनारायण व्रत कथायां पंचमोध्याय। वृंदावन बिहारी लाल की जय, श्री कृष्ण भगवान की जय, उमापति महादेव की जय, शंकर भगवान की जय, दुर्गा मैया की जय, महालक्ष्मी माता की जय, महासरस्वती माता की जय, बगलामुखी माता की जय, 33 कोटि देवताओं की जय। ओम पार्वती पथ हर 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 महादेव।